सर्वेभ्यो नमो नमः। इयम् आकाशवाणी दिल्ली। सम्प्रति संस्कृतवार्तायां प्रस्तुता अस्ति वार्ता भारतीय ज्ञानपरम्परा नाट्यशास्त्रपरिप्रेक्ष्ये इत्यस्मिन् विषये। वार्ताकारः अस्ति प्रोफेसर सुमन कुमार झा। वस्तुतः भारतीय ज्ञानपरम्परा इति महान् विषयः। किमर्थं समग्र यत् भारतीयं ज्ञानं विद्यते तस्य ज्ञानस्य एका दीर्घा विस्तृता च परंपरा विद्यते। तस्यां परंपरायां वेदाद् आरभ्य साम्प्रतं यावत् अस्माकं या ज्ञानपरंपरा अस्ति सा ज्ञानपरंपरा कालक्रमेण प्रवहते। तत्र बहूनि शास्त्राणि बहूनि काव्यानि अस्यां परंपरायां विद्यन्ते। अस्यामेव परंपरायां भरतमुनि विरचितं नाट्यशास्त्रम् एकः महान् ग्रन्थः भारतीय नाट्यशास्त्र परंपरायां प्राप्यते। किमर्थं वदामि इति भरतमुनि विरचितं नाट्यशास्त्रं न केवलं नाट्यस्य, नाट्यप्रयोगस्य, नाट्यविधानस्य, रंगमञ्चस्य, अभिनयस्य, रसस्य, अलङ्कारस्य वा अपितु समग्र काव्यमयं यत् ज्ञानम् अस्ति तस्य ज्ञानस्य आकरो ग्रन्थः अयं विद्यते। वेदात् एव प्रारभ्यते अस्माकं सर्वाः ज्ञानपरम्पराः। यथा सर्वासां विद्यानां, सर्वेषां ज्ञानानां, सर्वेषां शास्त्राणाम् आरम्भः, प्रादुर्भावः अस्माभिः वेदेभ्यः एव अङ्गीक्रियते, तद्वत् एव नाट्यशास्त्रस्यापि, नाट्यविद्यायाः अपि, काव्यविद्यायाः उतवा अलङ्कारशास्त्रस्य, काव्यशास्त्रस्य, साहित्यशास्त्रस्यापि, समग्र साहित्यस्यापि प्रादुर्भावः अस्माभिः वेदेभ्यः एव अङ्गीक्रियते। यथा च उक्तं तत्र भरतमुनिना नाट्यशास्त्रे जग्राह पाठ्यम ऋग्वेदात् सामभ्यो गीतमेव च यजुर्वेदाद् अभिनयान् रसानाथर्वनादपि। अनेन ज्ञायते यत् नाट्यशास्त्रस्यापि प्रारम्भः, प्रादुर्भावः वेदात् एव विद्यते। अत्र विदुषां मध्ये नास्ति कश्चन सन्देहः। सम्प्रति भरतमुनि विरचितं यत् नाट्यशास्त्रमस्ति तस्मिन् नाट्यशास्त्रे 36 अध्यायाः प्राप्यन्ते। तेषु अध्यायेषु नाट्यशास्त्रस्य सर्वे विषयाः, नाट्यस्य सर्वे अङ्गाः, उपाङ्गाः यत् किमपि विद्यते तेषां सर्वेषां निरूपणं, प्रतिपादनं भरताचार्येण तेषु अध्यायेषु तत्र कृतम् अस्ति। तत्र सर्वप्रथमं प्रथमे अध्याये नाट्योत्पत्ति संदर्भे यत् अस्माकं बहु श्रुतं ज्ञानम् अस्ति, या अस्माकं भारतीय परंपरा अस्ति, तां परंपराम् अनुसृत्य एव भरताचार्येण नाट्योत्पत्ति विषयकं सप्रमाणम् अयं विषयः तत्र निरूपितः प्रथमे अध्याये। अनेनैव क्रमेण तत्र द्वितीय अध्याये पुनः नाट्यमण्डप विषये, तृतीय अध्याये रङ्गदेव पूजनम् इति, चतुर्थे अध्याये ताण्डव नृत्यस्योत्पत्ति विषये, पंचमे अध्याये पूर्वरंग विषये, नान्द्याः विषये, प्रस्तावनायाश्च विषये, षष्ठाध्यायः रसाध्यायः अस्ति, यः तु महत्वपूर्णः। पुनः सप्तमाध्याये भावानां तत्र निरूपणम् अस्ति, अष्टमे अध्याये अभिनय निरूपणम् अस्ति, तत्र आंगिकं, वाचिकं, आहार्यं, सात्विकं च। पुनः नवमे अध्याये हस्ताभिनयः, दशमे अध्याये शरीराभिनयः, एकादशे अध्याये चारी विधानं, द्वादशे अध्याये मंडल विधानं, पंचदशे अध्याये गतिप्रचारः, षोडशे अध्याये अभिनय प्रवृत्तिः, धर्म व्यंजना च, रीति वृत्ति प्रवृत्ति, लोक धर्म, नाट्य धर्म प्रभृतीनां विषयानां तत्र निरूपणं विद्यते। पुनः पंचदशे अध्याये वृत्तानां परिभाषा नियमाश्च, सप्तमे अध्याये काव्य निरूपणं, 36 लक्षणानि, अलङ्काराः, दोषाः, गुणाश्च निरूपिताः सन्ति। एवमेव सप्तदशे अध्याये तत्र भाषा विधानं विद्यते, तत्र संस्कृतं, प्राकृतम्, अपभ्रंशः, पुनः ये प्राकृत भेदाः सन्ति तेषां सर्वासामपि तत्र निरूपणं प्राप्यते इति। सप्तदशे अध्याये पुनः काकुस्वरूप निरूपणं, 20 अध्याये रूपक भेदानां निरूपणं, 21 अध्याये नाट्यकथा वस्तु,
द्वाविंशति अध्याये वृत्तीनां तत्र विवरणं यथा भारती, सात्वती, कैशिकी, आरभटी एवमेव क्रमेण एकस्मिन् अध्याये आहार्याभिनयः, पुनः सामान्याभिनयः, पुनः चित्राभिनयः, पुनः सिद्धि देवी मानुषी सिद्धीनां, पुनः वाद्यानाम्, आतोद्यानाम् इत्यादीनां वर्णनं, ताललयादीनां, संगीत विषयक विषयानां, सर्वेषां नाट्य विषयानां तत्र एतेषु 37 अध्यायेषु भरतमुनिना सप्रमाणेन सप्रयोगेन तत्र उपस्थापितम् अस्ति इति। तब भरतमुनिना या परंपरा तत्र स्थापिता नाट्यशास्त्र ग्रंथे, नाट्यशास्त्रस्य समग्रं ज्ञानं, तस्य ज्ञानस्य पुनः परवर्तीषु ग्रंथेषु परवर्ती काले अन्यैः आचार्यैः तस्य पुनः पल्लवनम् उपस्थापितं। यथा तत्र नैके आचार्याः सन्ति, यथा सागरनन्दी महोदयः नाटकलक्षणरत्नकोश ग्रंथे अभिनय दर्पण इति नंदिकेश्वर विरचितः, दशरूपकम् इति धनंजय विरचितं, पुनः श्रृंगार प्रकाशे भोजराजेन, साहित्य दर्पणे विश्वनाथेन, नाट्यदर्पणे रामचंद्र गुणचंद्राभ्याम, रसार्णव सुधा कर ग्रंथे सिंहभूपालेन, संगीत रत्नाकरे सारंगदेवेन, रसमंजर्यां भानुदत्त मिश्रेण एवं क्रमेण भवप्रकाशेन भवप्रकाश ग्रंथे शारदातनयेन एते सर्वे आचार्याः नाट्यशास्त्रस्य विषयानां तत्र स्वस्वकालक्रमानुसारेण सर्वे आचार्याः विषयानां तत्र उपस्थापितवन्तः इति परंपरा अस्ति साहित्यशास्त्रस्य। भरतमुनेः वैशिष्ट्यं विद्यते यत् सर्वप्रथमं साहित्यशास्त्रस्य आकरः ग्रन्थः भरतमुनिना विरचितः। अयमेव ग्रन्थः साहित्यशास्त्रस्य प्रप्रथमः ग्रन्थः इति सर्वे आचार्याः एकस्वरेण स्वीकुर्वन्ति, अङ्गीकुर्वन्ति च। तत्र महान् विषयः, यथा षष्ठाध्याये यः विषयः अस्ति विभावानुभाव व्यभिचारी संयोगात् रस निष्पत्तिः, इदं सूत्रम् अस्ति नाट्यशास्त्रस्य षष्ठे अध्याये। तं सूत्रम् अवलम्ब्य परवर्ती काले विभिन्नानि मतानि व्याख्यानानि च प्राप्यन्ते। तत्र सर्वप्रथमः अभिनवभारत्यां अभिनवगुप्ताचार्येण सर्वेषां व्याख्यानानां तत्र वर्णनं कृतं। पुनः मम्मटाचार्येण काव्यप्रकाशग्रन्थे अपि प्रमुखरूपेण चतुर्णां व्याख्यानानां तत्र वर्णनम् अस्ति। तत्र प्रथमं व्याख्यानमस्ति भट्टलोल्लटस्य, यत् व्याख्यानम् उत्पत्तिवादनाम्ना ज्ञायते। पुनः द्वितीयं व्याख्यानमस्ति भट्टशङ्कुकस्य, तत् व्याख्यानं तद्मतम् अनुमीतिवादनाम्ना ज्ञायते। तृतीयं यत् मतमस्ति तन्मतमस्ति भट्टनायकस्य, तन्मतं भुक्तिवादनाम्ना ज्ञायते। पुनः चतुर्थं यत् मतमस्ति सर्वाधिकं महत्त्वं तस्य मतस्य विद्यते, तन्मतमस्ति अभिव्यक्तिवादनाम्ना प्राप्यते संस्कृतसाहित्यशास्त्रग्रन्थेषु इति। अनेन क्रमेण नाट्यशास्त्रस्य या परंपरा भरताचार्येण नाट्यशास्त्रग्रन्थे आविर्भूता, सा परंपरा परवर्तीकाले सर्वैः साहित्यशास्त्राचार्यैः, विशेषरूपेण नाट्यशास्त्राचार्यैः सविशेषेण स्वस्वग्रन्थे निरूपिताः, प्रतिपादिताः। अनेन इदं स्पष्टं भवति यत् भारतीयज्ञानपरम्परायाः, भारतीयचिन्तनस्य, भारतीयमेधायाः अत्यन्तं महत्त्वपूर्णः ग्रन्थः अस्ति नाट्यशास्त्रम्। अनेन ज्ञायते यत् नाट्यशास्त्रं न केवलं नाट्यशास्त्रस्य अपितु समग्र साहित्यशास्त्रस्यापि मूलग्रन्थः विद्यते। इदानीं भवद्भिः श्रुता संस्कृतवार्ता। तत्र विषयः आसीत् भारतीयज्ञानपरम्परा नाट्यशास्त्रपरिप्रेक्ष्ये। वार्ताकारः आसीत् प्रोफेसर सुमन कुमार झा। अनेन एव अयं कार्यक्रमः सम्पन्नो भवति। नमो नमः।